ఇప్పుడు ప్రజ్ఞా డాన్బరీ నుంచి హయగ్రీవ స్తోత్రం చెప్తారు పిల్లలు. సాత్విక్ అడ్డాల, ప్రణవ్ బండ్ల, లాస్యప్రియ వడ్లమాని, సుహాస్ వక్కలపూడి, సింధుజ పత్తిపాటి, ఆష్నా మానేపల్లి, ధీరజ్ బనాల, అమిత్ బనాల, ఆదర్శ్ కందుల, ప్రణతి అయ్యదేవర వీళ్ళందరూ కలిసి హయగ్రీవ స్తోత్రం స్తుతిస్తారు. హయగ్రీవుడు అంటే హయము శిరస్సు కలవాడు అని. హయము అంటే గుర్రం. గుర్రం తలకాయతో ఉన్న దేవుడే హయగ్రీవుడు. ఈ హయగ్రీవుడు ఎవరు అంటే శ్రీ మహావిష్ణు అవతారమే హయగ్రీవుడు. గణపతిలానే హయగ్రీవుని కూడా నాలెడ్జ్ కోసం ప్రార్థిస్తారండి. ఈ పిల్లలందరికీ కూడా వాళ్ళతో పాటు మనకు కూడా బోల్డ్ అంతా నాలెడ్జ్ కావాలని మనం కూడా ప్రార్థిద్దాం పిల్లలతో పాటు. Is it on? It's not on. It's not on. It's not. Hayagriva is an avatar of Sri Mahavishnu. He is worshipped as the god of knowledge and wisdom. Hayagriva has a human body with a horse's head, brilliant white in color, with white garments and seated on a white lotus. Hayagriva represents the triumph of pure knowledge, guided by the hand of God, the demonic forces of passion and darkness. Hayagriva's blessings are sought when beginning secular and sacred subjects. The Hayagriva Stotram is narrated by Sri Vedanta Desikan. Please enjoy the great Hayagriva Stotram recited by Danbury Pragya Module 3 students. Jai Shri Ram. Asmadgurubhyo namaha. Jnananandamayam Devam Nirmalaspatikakrutim Adharam Sarvavidyanam Hayagrivamupaasmahe. Swatasiddham Soddaspatikamani Hubrat Pratipatam Sudasadrichibihi Bhiravada Tatribhuvanam Anantei Shreyanteihi Anuvihita Hesha Halahalam Hatta Seshavadyam Hayavanamiri Mahi Mahaha Samaharasam Pratipadam Rucham Dhama Yajusham Laya Pratyuhanam Lahari Vitatir Bodha Jaladehe Katadar Pakshubhyata Katakakula Kola Halabhavam Haratvantar Dvantam Hayavadnahesha Halahalaha Prachi Sandhya Kachidantarnisayaha Pragya Drusheranjana Srirapurva Bhakti Vedan Bhatumeva Jivaktra Vaji Sakya Vasudevasya Murtihi Visuddha Vijnana Ghanaswarupam Vijnana Visranana Baddha Diksham Dayanidim Dehabrutam Saranyam Devam Hayagrivam Prapadye Apaurushayayrapi Vak Prapanchaihi Adhyapite Bhuti Madrishtaparam
तु अन्नहं मुग्ध इति त्वयैव कारुण्यतो नातकटाक्षणीयः दाक्षिण्यरम्या गिरिशस्य मूर्तिः देवी सरोजासनधर्मपत्नी व्यासादयोऽपि व्यपदेस्य वाचः स्फुरन्ति सर्वे तव शक्तिलेशैः मन्दोपविश्यन्नियतं विरिञ्चः वाचां निधे वञ्चितभागधेयः दैत्यापनीतान् दययैव भूयोऽपि अध्यापयिष्यो निगमान् न चेत्त्वम् वितर्कडोलां व्यवधूय सत्त्वे बृहस्पतिं वर्तयसे यतस्त्वं तेनैव देव त्रिदशेश्वराणाम् अस्पृष्टडोलायितमाधिराज्यम् अग्नौ समिधाक्षिषि सप्ततन्तोः आतस्तिवान् मन्त्रमयं शरीरम् अखण्डसारैर्हविषां प्रदानैः आप्यायनं व्योम सदां विदत्से यन्मूलमीदृक् प्रतिभाति तत्त्वम् यामूलमाम्नाय महाद्रुमाणां तत्त्वेन जानन्ति विशुद्धसत्त्वाः त्वामक्षरामक्षरतातृकान्ते अव्याकृतात् व्याकृतवानसि त्वं नामानि रूपाणि च यानि पूर्वं सन्ति तेषां चरमां प्रतिष्ठां वागीश्वरत्वां त्वदुपज्ञवाचः मुक्तेन्दुनिष्यन्दविलोभनीयां मूर्तिं तवानन्दसुधा प्रसूतिं विपश्चितश्चेतसि भावयन्तो वेलामुदारामिव दुग्धसिन्धोः मनोगतं पश्यति यः सदा त्वां मनीषिणां मानसराजहंसं स्वयं पुरोभावविवादभाजः किं कुर्वते तस्य गिरो यदार्हम् अपेक्षणार्थं कलयन्ति ये त्वाम् आप्लावयन्तं विशदैः मयूकैः वाचां प्रवाहैः अनिवारितैस्ते मन्दाकिनीं मन्दयितुं क्षमन्ते स्वामिन् भवद्ज्ञानसुधाभिषेकात् वहन्ति धन्याः पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अङ्गेष्विवानन्ददुमङ्कुरन्तम् स्वामिन् प्रति च हृदयेन धन्याः त्वद्ज्ञानचन्द्रोदयवर्तमानम् अमान्तमानन्दपयोधिमन्तः पयोभिरक्ष्णां परिवाहयन्ति स्वैरानुभावाः स्वददीनभावाः संवृत्तवीर्यास्त्वदनुग्रहेण विपश्चितो नाततरन्ति मायां वैहारिकीं मोहनपिञ्चकान्ते प्राङ्निर्मितानां तपसां विपाकात् प्रत्यग्रनिःश्रेयससम्पदो मे समेधिशीरं स्तव पादपद्मे सङ्कल्पचिन्तामणयः प्रणामाः विलुप्तमूर्धन्यलिपिक्रमाणां सुरेन्द्रचूडापदलालितानां
त्वदङ्घ्रिराजीवरजः कनानां भूयान् प्रसादो मयि नाथ भूयात्। हरिस्फुरन्नूपुरचित्रभानु प्रकाशनिर्धूततमोऽनुषङ्गां पदद्वयीं ते परिचिन्महेन्तः प्रबोधराजीव विभात सन्ध्याम्। त्वत्किङ्करालङ्करणोचितानां त्वयैव कल्पान्तरपालितानां मञ्जुप्रनादं मणिनूपुरन्ते मञ्जूषिकां वेदगिरां प्रतीमः। संचिन्तयामि प्रतिभादशास्तान् सन्धुक्षयन्तं समयप्रदीपान् विज्ञानकल्पद्रुमपल्लवाभं व्याख्यानमुद्रामदरं ते। चित्ते करोमि स्फुरिताक्षमालं सव्येतरं नाटकरं त्वदीयं नानामृतोदञ्चनलालसानां लीलागतियन्त्रमिव स्फुराणाम्। प्रबोधसिन्धोररुणैः प्रकाशैः प्रवालसङ्घातमिवोद्वहन्तम् विभावये देव सपुस्तकन्ते वामं करं दक्षिणमाश्रितानाम्। तमांसि भित्त्वा विशदैः मयूखैः सम्प्रीणयन्तं विदुषश्चकोरान् निशामये त्वां नवपुण्डरीके शरद्गणे चन्द्रमिव स्फुरन्तम्। तिष्ठन्तु मे देव सदा त्वदीयाः दयातरङ्गानुचराः कटाक्षाः श्रोत्रेषु पुंसाममृतं क्षरन्तीं सरस्वतीं संश्रितकामधेनुम्। विशेषवित्पारिषदेषु नाथ विदग्धगोष्ठी समराङ्गणेषु जिगीषतो मे कवितार्किकेन्द्रान् जिह्वाग्रसिंहासनमभ्युपेयाः। त्वां चिन्तयन् त्वन्मयतां प्रपन्नः त्वामुत्गृह्णन् शब्दमयेन धाम्ना स्वामिन् समाजेषु समेदिशीया स्वच्छन्दवादाः बद्धसूरः। नानाविधानामगतिः कलानां न चापि तीर्थेषु कृतावतारः ध्रुवं तवानाथपरिग्रहायाः नवं नवं पात्रमिदं दयायाः। कम्पनीयान्यपनीतिभेदैः अलङ्कृशीरन् हृदयन्मदीयम् शङ्काकलङ्कापगमोज्ज्वलानि तत्त्वानि सम्यञ्चि तव प्रसादात्। व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैः अंशुभिः प्लावयन्माम् आविर्भूयातनगमहिमा मानसे वागदीशः। व्याख्यामुद्रां करसरसिजैः
पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैः अंशुभिः प्लावयन् माम् आविर्भूयात्तनगमहिमा मानसे वागधीशः वागर्धसिद्धिहेतोः पठत हयग्रीवसंस्तुतिं भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचितामेताम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। जय श्रीमन्नारायण।